शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यतोऽन्वयाति तरदच्चार्तेष्वभिघ्नस्वराट् तेन ब्रह्मकृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यदा विनिमयो यत्र त्रिसर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। प्रोचितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमस्त्रवस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरगो रसिका भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकादर आजुहाव पुत्रेदि तन्मयदया तरवोऽभिनेदु तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिल श्रुतिसारमेघमध्यात्मदीपितमतितीर्षितां संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्रमद्रतुनिस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्धं न्यविदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं पूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासदां पुरतो मम भूते महर्भिर्या इमा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष्ठ भगवान् भजांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः। चतुर्थोऽध्यायः नारद उवाच एवं मृतशतधृतिर्हिरण्यकशिपोरथ प्रादातत्ततपसा प्रीतो वरांस्तस्य सुदुर्लभान् ब्रह्म उवाच ताते मे दुर्लभा पुंसां यान् वृणीषे वरान् मम तदापि विदराम्यङ्ग वरान् यदपि दुर्लभान् ततो जगाम भगवान् अमोकानुग्रहो विभुः पूजितो सुरवर्येण स्तूयमान प्रजेश्वरैः एवं लब्धवरो दैत्यो बिभ्रद्धे ममयं वपुः भगवत्यः करो द्वेषं भ्रातुर्वदमनुस्मरन् स विजित्य दिशः सर्वा लोकां क्षत्रीन् महासुरः देवासुरमनुष्येन्द्रान् गन्धर्वगरुडोरगान् सिद्धचारण विद्याद्रान् ऋषीन् पितृपदीन् मनून् यक्षरक्षपिशाचेशान् प्रेतभूतपदीनध सर्वसत्त्वपति जित्वा वशमानीय विश्वजित् जकार लोकपालानां स्थानानि सकतेजसा देव्यो ध्यानश्रिया जुष्टम् अध्यास्ते स्मत्रिविष्टपम् महेन्द्रभवनं साक्षान् निर्मितं विश्वकर्मणा त्रैलोक्यलक्ष्म्यमायतन मध्यवासाखिलन्मदद्। यत्र विद्रुमसोपाना महामारगदा भुवः यत्र स्वाडिगगुड्यानि वैडूर्यस्तम्भपङ्क्तयः यत्र चित्रविधानानि पद्मरागसनानि च पयफेन निभायस्य मुक्तादाममपरिचिताः कुम्भक्तिर्भूपुरैर्देव्य शब्दयद्य इदस्ततः रत्नस्थलीषु पश्यन्ति सुदति सुन्दरं मुखम् तस्मिन् महेन्द्रभवने महाबलो महामना निर्जितलोक एकराट् रेमेऽपि वन्द्याकृयुगः प्रतापितैर्जूतचण्डशासनः तमङ्गमत्तं मधुनोरुगन्धिना
विवृत्ततां राक्षसेदक्ष्ण्यपुपाः उपासदोपायनपाणिभिर्विना त्रिभिस्तपो योगबलौजसां पदं जगुर्महेन्द्रासनमोजसा स्थितं विश्वासवस्तु बुरुदोभयादयः गन्धर्वसिद्धा ऋषयास्तु वन्मुहुर्विद्याधरा अप्सरसरश्च पाण्डव स एव वर्णाश्रमिभिः क्रतुभिर्भूरि दीक्षिणैः युज्यमानो हविर्भागान् अग्रहीत् स्वेन तेजसा अकृष्ट अकृष्टपच्या तस्यासीत् सप्तद्वीपपदीमहि तदा कामदुःखादौस्तु नानाश्चर्यपदं नभः रत्नाकराश्च रत्नौकां तत्पत्न्यश्चोरुरुर्मिभिः क्षारसीधुकृदक्षौद्र अग्दिक्षीरामृदोदगाकां शैलाद्रोणीभिराक्रीडं सर्वर्तुषु गुणान् द्रुमाकां ददारल्लोकपालानाम् एक एव पृथग्गुणान् यस इथं निर्जितः ककुम्भेकराड्विषयान् प्रियान् यदोपजोषं भुञ्जानो नादृप्यदज्जितेन्द्रियः एवमैश्वर्यमत्तस्य दृप्तस्योचास्त्रवर्तिनः कालो महान् व्यदीयाय ब्रह्मशापमुपेयुषः तस्योग्रदण्डसंविघ्नाः सर्वे लोकासपालकाः अन्यत्र लब्धशरणाः शरणं ययुरच्युतं तस्य नमोऽस्तु तस्यै नमोऽस्तु काष्ठायै यात्रात्मा हरिरीश्वरः यद्गत्वा न निवर्तन्ते शान्तासन्न्यासिनो मलाका इति ते संयदात्मानः समाकिदधियो मलाका उपदस्तुर्ऋषिकेशं विनिद्रा वायुभोजनाका तेषामाविरभूतानि अरूपामेकनिस्वनां सन्नादयन्ती कगुबः साधूनामभयङ्करी मा वैष्टव्यबुधश्रेष्ठाः सर्वेषां भद्रमस्तु भग मद्दर्शनं हि भूतानां सर्वे श्रेयोपपत्तये ज्ञातमेतस्य दौरात्म्यं दैते पायापसदस्य च तस्य शान्तिं करिष्यामि कालं तावत् प्रतीक्षत यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्वेषः सभा आशु विनश्यति निर्वैराय प्रशान्ताय स्वसुधाय महात्मने प्रह्लादाय यदा द्रुह्येद् तदिष्येऽपि वटोर्जितम् नारद उवाच इत्युक्तालो प्रणम्य दिवौकसक न्यवर्तन्द गदोद्वेगा मेनिरे चासुरं हतं तैस्य दैत्यपते पुत्राश्चत्वारः परमाद्भुताः प्रह्लादोन्मुहांस्तेषां गुणैर्महदुपासकः ब्रह्मण्यशीलसम्पन्नः सत्यसन्धो जितेन्द्रियः आत्मवत् सर्वभूतानाम् एकप्रियसुहृत्तमः दासवंशं नतार्याङ्घ्रिः पितृवधीनवत्सलः भ्रातृवत्सदृशे स्निग्धो गुरुष्वीश्वरभावनः विद्यार्थरूपजन्माढ्यो मानस्तम्भविवर्जितः नोद्विग्नचित्तो व्यसनेषु निःस्पृहः श्रुतेषु दृष्टेषु गुणेषु वस्तुदृक् दान्तेन्द्रियप्राणशरीदधि सदा प्रशान्तकामो रहितासुरोऽसुरः यस्मिन् महद्गुणो राजन् गृह्यन्ते कविभिर्मुहुः न देदुनाभिधीयन्ते यदा भगवदीश्वरे यं साधुगादा सदसि रिपवोऽपि सुरा नृप प्रतिमानं प्रकुवन्ति किमुदान्येदभवास्त्रशाखा गुणैरलमसङ्ख्येयैर्माहात्म्यं तस्य सूच्यते वासुदेवे भगवति यस्य नैसर्गिकी दधीः न्यस्तक्रीडनको बालो
जडवत्तमनस्तया कृष्णग्रहगृहीतात्मा न वेद जगदीदृशम् आसीनपर्यटनश्नशन् शयानप्रबिवलन् ब्रुवन् नानुसन्दत्तयेदानि गोविन्दपरिरम्बितक क्वचिद्रुदति वैकुण्ठ छिन्दाशबलचेदनक क्वचिद्दस्सदि तच्चिद्दा आह्लाद उद्गायदि क्वचित् नदति क्वचिदुत्खण्डो विलजो निरत्यदि क्वचित् क्वचित् तद्भावनायुक्त तन्मायोऽनुजगारः प्रजित्पुलगसुष्णीमाम् आस्ते संस्पर्श निर्वृदक आस्पन्दप्रणयानन्द सलिलामीलीशते क्षणः स उत्तमश्लोकपदारविन्दयोर्निषेवया किञ्जन संगलब्धया तन्वन्परां निर्वृतिमात्मनो मुहुर्दोसङ्गदीनान्यमनःशमं व्यदात् तस्मिन् महाभागवते महाभागे महात्मनि हिरण्यकशिपो राजन्नरगोदखमात्मजे युधिष्ठिर उवाच देवर्ष एतदिच्छामो वेदितुं तव सुव्रता यदात्मजाय शुद्धाय पिदादात् साधवेह्यहं पुत्रान् विप्रतिकूलान् स्वान् पितरः पुत्रवत्सलाः उबालबन्धे शिक्षार्थं नैवाकम् अपरो यथा किमुतानुवशान् साधुम् अस्तादृशान् गुरुदेवतान् एतत् कौतूहलं ब्रह्मन् अस्माकं विदमप्रभो पितुपुत्राय यद्वेषो मरणाय प्रयोजितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरिते चतुर्थोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द थैंक यू।